प्रतिदिनं एताः वीद्यः एतस्य बालकस्य कृते प्रतीक्षां कुर्वन्तः भवन्ति, किन्तु अद्य एकमेव गृहम् अस्य बालकस्य कृते प्रतीक्षां करोति। महोदय, भवान् किमर्थं पत्रपेटिकायाः पिधानं कृतवान्? इच्छया एवं कृतवान्। भवान् आगत्य मां दृष्ट्वा पत्रिका मम हस्ते संस्थाप्य गच्छतु अच्छा। किमर्थं महोदय? एवं करोति चेत् भवतः कार्ये बाधा भवति किल, समयः अपि नष्टः भवति। प्रतिदिनम् एवं करोति चेत् 50 रूप्यकाणि अधिकं ददामि। शृणु स्वयमेव त्वं मार्जय। मम पत्नी दिवङ्गता। अहं मम पुत्रं पुत्रीं च पठनार्थं विदेशं प्रेषितवान्। तौ तत्रैव वसतः। इदानीम् अहमत्र एकाकी अस्मि। अहं पत्रिकां पठितुं न शक्नोमि, सम्यक् न दृश्यते। परन्तु द्वारताडनशब्दं श्रोतुं शक्नोमि। प्रतिदिनं कोऽपि परिचितः आगच्छति चेत् उत्तमं भवति। यस्य कस्यापि वाणीं शृणोमि चेत् तद्दिनं सम्यक् यापितमिव भाति। शृणु स्वयमेव त्वं मार्जय। एषा मम पुत्रस्य चरवाणीसङ्ख्या। कदाचिदपि अहं द्वारं न उद्घाटयामि चेत् एतस्यै सङ्ख्यायै दूरवाणीं करोतु वत्स। अस्तु महोदय। महोदय, महोदय। प्रत्येकं गृहमेका तथा वहति, हसितानि अश्रूणि च तत्र स्फुटति। पूर्वजनानां स्वरसंस्कृतयः भीतयः स्वप्नाः च गूढा वसन्ति। एषा मम पुत्रस्य दूरवाणीसङ्ख्या। कदाचिदपि अहं द्वारं न उद्घाटयामि चेत् एतस्यै सङ्ख्यायै दूरवाणीं करोतु वत्स। ప్రతి ద్వారం వెనుక ఒక జీవితం ఉంటుంది. మనం చేసే శబ్దం అంటే పలకరింపు వారి యొక్క ఒంటరి జీవనాన్ని దూరం చేస్తుంది. ప్రతి ద్వారం పృష్ఠతః ఏకం జీవనం భవతి
अस्माभिक्रियमाणः शब्दः कस्यचित् जनस्य विविक्ततां दूरीं करोति। आश्रूणि स्वयमेव त्वं मार्जय धैर्येण मार्गे त्वं गच्छ निश्चितं